ఇట్లా పట్టుకోరా నాలుగేళ్ళు అసలు ఓం శివాయ నమః ఓం మహాలక్ష్మీ నమః మహాగౌరీ నమః ఓం చండికాయ నమః ఓం సర్వజ్ఞాయ నమః ఓం సర్వలోకేశ్వర నమః సర్వకర్మఫలప్రదాయ నమః ఓం సర్వతీర్థమయే నమః ఓం పుణ్యాయ నమః ఓం దేవయోనయే నమః ఓం మయోనిజాయ నమః ఓం భూమిజాయ నమః ఓం నిర్గుణాయ నమః ఓం ఆధారశక్తే నమః ఓం ఐశ్వర్య ఓం నిర్గమాయ నమః ఓం నిరాకారాయ నమః ఓం సర్వకర్మవర్తిన్నే నమః ఓం సర్వలోకప్రియాయ నమః ఓం భాగ్యాయ నమః సర్వవిద్యా దేవతాయ నమః పార్వత్యే నమః దేవమాత్రే నమః అనీశాయ నమః విద్యావాసిన్యే నమః తేజోపత్యే నమః మహామాత్రే నమః కోటి సూర్యసమప్రభాయ నమః ఓం దేవతాయ నమః ఓం వక్తిరూపాయ నమః ఓం తేజసే నమః ఓం వర్ణరూపాయ నమః ओम गुणश्रया नमः ओम गुणवत्या नमः ओम गणत्रय विवर्जिता नमः ओम कर्मज्ञानप्रदाय नमः ओम कान्ताय नमः ओम सर्वसमकारिण्ये नमः ओम धर्मज्ञाने नमः ओम धर्मनिष्ठे नमः ओम सर्वकर्मविवर्जिता नमः ओम कामाक्षे नमः ओम कामसम्पन्ने नमः ओम कामक्रोधविवर्जिता नमः ओम शाङ्कर्ये नमः ओम शाम्भव्ये नमः ओम शान्ताय नमः ओम चन्द्रसूर्याग्निलोचनाय नमः ओम सुजनाय नमः ओम जयाभूषिताय नमः ओम जाह्नवे नमः ओम जनपूजिताय नमः ओम शास्त्राय नमः ओम शास्त्रमये नमः ओम नित्याय नमः ओम शुभाय नमः ओम चंद्रार्धमस्तकाय नमः ओम ब्राह्मण्ये नमः ओम ब्राह्मण्ये नमः ओम बाहार्ये नमः ओम कराले नमः ओम कल्पाय नमः ओम कृष्णपिङ्गलाय नमः ओम ब्राह्मण्ये नमः ओम नारायण्ये नमः ओम रौद्राय नमः ओम चन्द्रांतदापरिवृताय नमः ओम ज्येष्ठाय नमः ओम इंद्राय नमः ओम इंदिराय नमः ओम महामाये नमः ओम जगत्सृष्टिकारिणे नमः ओम ब्रह्माण्डकोटिसंस्थानाय नमः ओम कामिन्ये नमः ओम कमलालये नमः ओम कात्यायन्ये नमः ओम कलातीताय नमः ओम कालसंहकारिण्ये नमः ओम योगिनिष्ठाय नमः ओम योगिगम्याय नमः योगिज्ञाय नमः ओम तपस्विन्ये नमः ओम ज्ञानरूपाय नमः ओम निराकाराय नमः ओम भक्ताभीष्टफलप्रदाय नमः ओम भूतात्मकाय नमः ओम भूतमात्रे नमः ओम भूतेश्वरे नमः ओम भूतधारिण्ये नमः ओम स्वधा नारीमत्यकटाय नमः ओम शराधारादिवर्जिन्ये नमः ओम मोहिताय नमः ओम अंशुभवाय नमः ओम शुभ्राय नमः ओम सूक्ष्माय नमः ओम मात्राय नमः ओम निरासाय नमः ओम निमग्नाय नमः ओम नीलसङ्कासाय नमः ओम नित्याय नमः ओम नन्दिन्ये नमः ओम हराय नमः ओम पराय नमः ओम सर्वज्ञानप्रदाय नमः ओम अनन्ताय नमः ओम सत्याय नमः ओम दुर्लभारूपिण्ये नमः ओम सरस्वत्यै नमः ओम सर्वगताय नमः ओम सर्वाभीष्टप्रदाय नमः ओम श्री दुर्भा अंबिका देवताभ्यो नमः नानार्धस्य परिमलपत्रपुष्पैनान्तम् अष्टोत्तरशतनामां पुष्पभूजे कुङ्कुमं समर्पयामि धूपमाग्रापयामि धूपं समर्पयामि अपः सुगन्धसिक्तानि सिक्लेतावसमे गृहे नीच देवी मातरग्श्रियं वासयामे कुले वनस्पति रसोद्भूतो गंधाढ्यो गंध उत्तम आग्रे सर्वदेवानां धूपोऽयं प्रतिगृहाम् ओम श्री दुर्गाय नमः धूपमाग्रापयामि धूपदीपानान्तरं निष्पाक्षाब्दीपं दर्शयामि आर्द्रां पुष्करिणीं विष्णुं पिङ्गलां पद्मवाणीं चन्द्रां हिरण्मयीं लक्ष्मीशा तदेदो महावः राज्यं द्रविडसंयुक्तं हिनायोजं मया गृहोनं मङ्गलं प्रेम भक्त्या दीपं प्रयच्छामि देवदेवाय परमात्मने नरकाद्यो राज्यभ्यः ज्योतिर्मयी अस्तु मङ्गलम् धूपदीपानान्तरः शुद्ध आचमने समर्पयामि नैवेद्यं